सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। राजा विक्रमसिंहः महान् कलापोषकः। तस्य आस्थाने बहवः कलाकाराः आसन्। सर्वे अपि तस्य कलाप्रीतिं प्रशंसन्ति स्म। किन्तु मन्त्रिणः खेदः तु प्रजापरिपालने महाराजस्य अधिकम् अवधानं नास्ति इति। कथं महाराजः विवेकमार्गं प्रति आनेतव्यः इति मन्त्री दिवानिशम् अचिन्तयत्। एकदा मन्त्री महाराजम् उपसर्प्य अवदत्, प्रभो, अस्माकं राज्ये एव बहवः कलाकाराः सन्ति, शिल्पिनः अपि सन्ति। तेषां त्यागः, परिश्रमः, सेवामनोभावना इत्यादीनां विषये अस्माभिः अवधानं न दत्तम् एव इति। एवं तर्हि तेभ्यः गौरवान्वितं पुरस्कारं दद्मः इति सहर्षम् अवदत् महाराजः। अस्माभिः दीयमानस्य पुरस्कारस्य पारितोषिकस्य वा अपेक्षा नास्ति तेषां। परिश्रमेण क्रियमाणात् कार्यात् एव तेषां सन्तोषः, सन्तृप्तिः च इति मन्त्री चातुर्येण अवदत्। तर्हि इदानीमेव चल, तादृशानां महानुभावानां दर्शनं करवाम। अहं तु कलाराधनमेव देवाराधनं भावयामि इति वदन् महाराजः मन्त्रिणा सह प्रस्थितवान् एव। महाराजः, मन्त्री च रथम् आरुह्य नगरात् बहिः प्रस्थितवन्तौ। घण्टाः यावत् प्रयाणं कृत्वा हरिद्वर्णैः प्रपूरितानि कृषिक्षेत्राणि प्राप्तवन्तौ। क्षेत्रे कृषिकाः परिश्रमेण कार्यं कुर्वन्तः आसन्। मन्त्री रथं स्थगयित्वा रथात् अवतीर्य अवदत्, प्रभो, एते कृषिकाः परोक्षरीत्या कलाकाराः एव। स्वकीयां कृषिकलां कुत्रापि न प्रदर्शयन्ति ते। किन्तु ते यदि कृषिकलां, धान्यवृद्धिं च त्यजेयुः तर्हि वयं सर्वे अन्नाहारं विना मरणं प्राप्नुयाम। वृष्टिघर्म शैत्यादीनां परिज्ञानं विना क्षेत्रेषु परिश्रमं कुर्वन्ति ते इति। महाराजः किमपि न अवदत्। मन्त्री कथनम् अन्ववर्तयत्। एते पुरस्कारादिकं न इच्छन्ति, परोपकारमात्रम् एतेषां स्वभावः इति। मन्त्रिणः आशयम् अवगतवान् राजा अपृच्छत्, एतेषां निमित्तं वयं किं कर्तुं शक्नुयाम इति। प्रभो, कासारतडागयोः जलाशयादीनां च अभावात् सम्भ्रान्ताः सन्ति एते। अतः कूपजलाशयादयः निर्मिताः चेत् एते उपकृताः स्युः इति अवदत् मन्त्री। महाराजः मन्त्रिणः वचनम् अङ्गीकृत्य अवदत्, यावच्छीघ्रं कूपजलाशयानां निर्माणव्यवस्था भवतु इति। ततः ग्रामेषु सर्वत्र जलाशयाः, कूपाः, तडागाः च निर्मिताः। अथ एकदा महाराजस्य आध्यक्ष्ये कृषिकाणां सभा आयोजिता मन्त्रिणा। अग्रिमे वर्षे ये अधिकतया धान्यं वर्धयेयुः तेभ्यः पुरस्कारः दास्यते इति अघोषयत् महाराजः। सर्वे अपि जनाः सन्तुष्टाः सन्तः मन्त्रिणः चातुर्यं, बुद्धिमत्तां च अश्लाघन्त।